ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै नमः। ॐ नमो भगवौ गोमयस्य सिद्धस्य बुद्धस्य अक्षिणस्य भास्वरी ह्रीं नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै नमः। ॐ नमो भगवौ गोमयस्य सिद्धस्य बुद्धस्य अक्षिणस्य भास्वरी ह्रीं नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै नमः। ॐ नमो भगवौ गोमयस्य सिद्धस्य बुद्धस्य अक्षिणस्य भास्वरी ह्रीं नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै नमः। ॐ नमो भगवौ गोमयस्य सिद्धस्य बुद्धस्य अक्षिणस्य भास्वरी ह्रीं नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै नमः। ॐ नमो भगवौ गोमयस्य सिद्धस्य बुद्धस्य अक्षिणस्य भास्वरी ह्रीं नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै नमः। ॐ नमो भगवौ गोमयस्य सिद्धस्य बुद्धस्य अक्षिणस्य भास्वरी ह्रीं नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै नमः। ॐ नमो भगवौ गोमयस्य सिद्धस्य बुद्धस्य अक्षिणस्य भास्वरी ह्रीं नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै नमः। ॐ नमो भगवौ गोमयस्य सिद्धस्य बुद्धस्य अक्षिणस्य भास्वरी ह्रीं नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं
महालक्ष्म्यै नमः। ॐ नमो भगवौ गोमयस्य सिद्धस्य बुद्धस्य अक्षिणस्य भास्वरी ह्रीं नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै नमः। ॐ नमो भगवौ गोमयस्य सिद्धस्य बुद्धस्य अक्षिणस्य भास्वरी ह्रीं नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै नमः। ॐ नमो भगवौ गोमयस्य सिद्धस्य बुद्धस्य अक्षिणस्य भास्वरी ह्रीं नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै नमः। ॐ नमो भगवौ गोमयस्य सिद्धस्य बुद्धस्य अक्षिणस्य भास्वरी ह्रीं नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै नमः। ॐ नमो भगवौ गोमयस्य सिद्धस्य बुद्धस्य अक्षिणस्य भास्वरी ह्रीं नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै नमः। ॐ नमो भगवौ गोमयस्य सिद्धस्य बुद्धस्य अक्षिणस्य भास्वरी ह्रीं नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै नमः। ॐ नमो भगवौ गोमयस्य सिद्धस्य बुद्धस्य अक्षिणस्य भास्वरी ह्रीं नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै नमः। ॐ नमो भगवौ गोमयस्य सिद्धस्य बुद्धस्य अक्षिणस्य भास्वरी ह्रीं नमः स्वाहा।
ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै नमः। ॐ नमो भगवौ गोमयस्य सिद्धस्य बुद्धस्य अक्षिणस्य भास्वरी ह्रीं नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै नमः। ॐ नमो भगवौ गोमयस्य सिद्धस्य बुद्धस्य अक्षिणस्य भास्वरी ह्रीं नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै नमः। ॐ नमो भगवौ गोमयस्य सिद्धस्य बुद्धस्य अक्षिणस्य भास्वरी ह्रीं नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै नमः। ॐ नमो भगवौ गोमयस्य सिद्धस्य बुद्धस्य अक्षिणस्य भास्वरी ह्रीं नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै नमः। ॐ नमो भगवौ गोमयस्य सिद्धस्य बुद्धस्य अक्षिणस्य भास्वरी ह्रीं नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै नमः। ॐ नमो भगवौ गोमयस्य सिद्धस्य बुद्धस्य अक्षिणस्य भास्वरी ह्रीं नमः स्वाहा।